श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करम्। अपार करुणासिन्धुं ज्ञानदं शान्तरूपिणं श्रीचन्द्रशेखरगुरुं प्रणमामि मुदान्वहम्। चक्षुषः पिता मनसा धीरो घृतमेने अजनन्नं नामाने यदेदन्ता अदादृहन्त पूर्व आदिद्या वा पृथिवी अप्रथेताम् विश्वकर्मा विमाना आद्याया धाता विधाता पारमोदसन्द्रक तेषामिष्टानि समिषामादन्ति यत्रा सप्तर्षीन् पर एकामाहुः। यो नः पिता जानिता यो विधाता धामा निवेद भुवनानि विश्वा यो देवानान्नामधा एका एव तज्ञासम् प्रश्नम् भुवनायन्त्यन्या तदायाजन्तद्रवीणग्गासमस्मार्षायः पूर्वे जरितारो न भूना असूर्ते सूर्ते रजासि निषत्ये ये भूतानि समकृण्वन्निमानि परो दिवा परयेना पृथिव्या परो देवेभिरसूरैर्यदस्ति कग्रस्विद्गर्भम् प्रथमम् दध्रापो यत्र देवाः समपश्यन्त पूर्वे तमिद्गर्भम् प्रथमम् दध्रापो यत्र देवाः समगच्छन्त विश्वे अजस्य नाभा अध्येकमर्पितम् यस्मिन् विश्वानि भुवनानि तस्थुः न तम् वेदाथय इमा गजानान्यद्युष्माकमन्तारम् बभूव निहारेण प्रावृता जल्प्या च सुसृपा उक्थशासश्चरन्ति विश्वकर्मा ह्यजनिष्टदेव आविद्गन्धर्वो आभवद्वितीयाः तृतीयः पिता जानितौषाधीनामपाङ्गर्भम् व्यादधात् पुरुत्रा आशुशिशानो वृषभो न भीमो घानाघनः क्षोभानश्चर्षणीनाम् सङ्क्रन्दानो निमिष एकवीरः शतज्ञसेना अडयत्साकमिन्द्राः सङ्क्रन्दानेन निमिषेण जिष्णुना युत्कारेण दुष्यवनेन धृष्णुना तदिन्द्रेण जयदत्साहध्वैयुधो नर इषो हस्तेन वृष्णा सैषो हस्तैस्तनेषङ्गिभिर्वशी सर्गस्रष्टा स युध इन्द्रो गणेन सर्गासृष्टजित्सोमपाबाहुषद्युवृधन् वा प्रदेहिताभिरस्ता बृहस्पते परीदीयार्थेन रक्षोहामित्रा अपबाधमानः प्रभञ्जन् सेनाः प्रमृणो युधाडयन् अस्माकामेध्यवितारथानाम् बलविज्ञायस्थवीरः प्रवीरः सहस्वान् वाजी सहमान उग्रः अभिवीरो अभिसत्त्वा सहोजाजैत्रामिन्द्ररथमातिष्ठ गोविद गोत्रभिदम् गोविदम् वज्राबाहुञ्जयन्तमज्म प्रमृणन्तमोजासा इमज्ञास जाता अनो वीरयध्वमिन्द्रज्ञासखायो अनुसग्गाराभध्वम् अभिगोत्राणि सहसा गाहमानोदयो वीरः शतमन्युरिन्द्राः दुष्यवनः प्रोतनाशाळा युध्योऽस्माकज्ञासेना अवतु प्रयुत्सु। इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा यज्ञः पुर एतु सोमाः। देवसेनानामभिभञ्जतीनाम् जयन्तीनाम् मरुतो यन्त्वग्रम्। इन्द्रस्य वृष्णो वरुणस्य राज्ञा आदित्यानाम् मरुताज्ञाशर्धा उग्रम्। महामानसाम् भुवनच्यवानाम् घोषो देवानाम् जयातामुदस्थात्। ओ।